इषु धिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमस्त्रिकाभिभ्यो विघाकुं सद्भ्योमुष्णतां पतये नमो नमो सिमभ्यो नत्पञ्चरभ्यः प्रकृन्तानां पतये नमो नमः पुष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नमः इषुमभ्यो धन्वाभिभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आदित्सभ्यो विसर्जभ्यश्च वो नमो नमोऽस्यभ्यो विद्यभ्यश्च वो नमो नमः आसीनेभ्यः शनानेभ्यश्च वो नमो नमः स्वपद्भ्यो जागृद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः अश्वेभ्योऽश्वपतिभ्यश्च वो नमः व्याधिनीभ्यो विद्यन्तीभ्यश्च वो नमो नमः मुकनाभ्यस्त्रगुंहनीभ्यश्च वो नमो नमो वृद्धेभ्यो वृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमः दक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः कुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः विषुकृभ्यो धर्मकृभ्यश्च वो नमो नमो मृगजभ्यः शनिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युत्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो दिशाय च शिपिविष्टाय च नमो मेढुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्रिजाय च प्रथमाय च नमः आशवे च अधिराय च नमः शीघ्रिजाय च शीघ्राय च नमः ऊर्व्याय च विस्मन्याय च नमः स्नोदस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपगल्भाय च नमो च घन्याय च बुद्धिजाय च नमः सोऽभ्याय च प्रतिसमजाय च नमो जाम्याय च क्षेम्याय च नमो पूर्वजाय च खन्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च श्रुताय च नमः शूराय च अभिन्दते च नमो वर्मणे च मनोथिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुभ्याय च हन्याय च नमो धन्ववे च प्रवृजाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने च यशोधिपते च नमस्ते क्षीणवे च युधने च नमस्तायुधाय च सुधन्वने च नमः स्तुत्याय च अध्याय च नमः काव्याय च नीत्याय च नमः स्तुत्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च भट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः नीलग्रीवाः श्रीगन्धाः श्रवाधः क्षमाचनाः नीलग्रीवाः श्रीगन्धादिवगं रुद्रावपश्रिताः ते वृक्षेण स्पिञ्जरा नीलग्रीवाविलोहिताः ये भूतानामधिपतयो विशिखासः कपर्दिनः ये अन्नेषु विद्यन्ति पात्रेषु पिबतोजनानि ये पथाम्बचर्क्षणनीलसुधायुधः ये तीर्थानि प्रसरन्ति सुगावन्तो निषञ्जिनः ये एतावन्तश्च भोजागुन्तश्च दिशो रुद्रावितस्थिरे एषागुं सहस्रयोजने वधन्वानि तन्मसि नमो भगवते रुद्राय नमस्ते रुद्रमन्यममुतो दैहते नमः नमस्ते अस्तुधन्वने बाहुभ्यामुदते नमः या तगिषुः शिवतमा शिवं बभूवते धनुः शिवा शरव्याजातपतजा नो रुद्रमृडज या ते रुद्रशिवा तनूरघोरापापकाशिनी यजानस्तनुभाषन्तमजादिविशन्ताभिचाकशीः यामिषुञ्जिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाञ्जिरित्रताम् कुरु माहि पुंसेः पुरुषम् जगत् शिवेन वचसाद्वाजिरिषाच्छा वदामसि यथा नः सर्वविद्जगदयक्ष्मकुम् सुमना असते अध्यवोचदधिभक्ता प्रथमो दीप्योऽभिषते अहेगश्च सर्वास्ताम्रो अर्णमुतबभ्रुस्सु मङ्गलः ये चैवागुम् रुद्रा अभितो दिक्षुश्रिता सहस्रशो वैशागुम् हेम धीमहे
असौजो वसल्पतिनीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नदः रजः उतैनं विश्वभूतानि सदृष्टो मृडजातिनः नमो अस्तु नीलग्रीवाय ओम नमो भगवते रुद्राय नमस्ते रुद्रमन्यवभूतो दैषवे नमः नमस्ते अस्तु धर्मणे बाहुभ्यामुतते नमः यातगिषुशिवतमा शिवं बभूवते धनुः शिवा शरव्या जातपतयानो रुद्रमृडया याते रुद्रशिवा तनूरघोरा पापकाशिनी तजानस्तनुभाषन्तमजाजिरिशन्ताभिचाकशीः यामिषुञ्जिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाञ्जिरित्रतां कुर्माहि पुंसीः पुरुषं जगत् शिवेन वचसा त्वाजिरिशाच्छा वदामसि यथा नः सर्वविज्जगदयक्ष्मगुं सुमना असत् अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषक् अहेतुश्च सर्वान् जम्भजन् सर्वाश्च जातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः ये चेमागुं रुद्रा अभितो दिक्षु श्रिताः सहस्रशो वैशागुं खेदधीमहे असौ यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदः रजः उतैनं विश्वभूतानि सदृष्टे उभाभ्यामुदते नमो बाहुभ्यां तपधन्मने परिते धन्मनो हेतिरस्मान् मृणक्तु विश्वतः अथो जयिषुभिस्तभारे अस्मन्निधेहितम् नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय विषीमते पथीनां पतये नमो नमो बभ्रकाय व्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीगिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राजातताविने क्षेत्राणां पतये नमो नमः सूतायाहन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रणे वानिजाय कक्षाणां पतये नमो नमो भवन्तये वारिवस्कृताय उषधीनां पतये नमो नमो उच्चैर्घोषाणां क्रन्दयते भक्तीनां पतये नमो नमः